ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। गतपाठः सर्वसमासान्तप्रकरणसम्बद्धः पाठः आसीत्। अन्तिमश्च पाठः आसीत्। सर्वसमासान्तप्रकरणस्य अन्तिमे अस्मिन् पाठे अस्माभिः तत्र न पूजनात् इति सूत्रादारभ्य तत्र कानिचन सूत्राणि समासान्तनिषेधविधायकानि पठितानि। न पूजनात् इति तत्र पूजनार्थात् परः तत्र समासस्थः यः शब्दः तस्मात् परः समासान्तः प्रत्ययः न भवति इति पठितम्। सुराजा अतिराजा इति उदाहरणद्वयं दृष्टं। तत्रैव स्वतिभ्यामेव इति वार्तिकेन कश्चन विशिष्टः नियमः अपि ज्ञातः। ततः परं किमः क्षेपे इति सूत्रं पठितं समासान्तनिषेधविधायकं। कुत्सितः राजा किन् राजा, कुत्सितः सखा किन् सखा इति उदाहरणं तत्र उदाहरणद्वयं दृष्टं। ततः अस्माभिः नञस्तत्पुरुषात् इति सूत्रं पठितं। तस्य अराजा असखा इति उदाहरणद्वयं दृष्टं। ततः पथो विभाषा इति अन्तिमं सूत्रं दृष्टं। तेन समासान्तः नाम नञ् पूर्वात् पथः वा समासान्तः नाम विकल्पेन समासान्तः भवति इति उक्तम्। अतः अपथम् अपन्थाः इति अस्माभिः तत्र रूपद्वयं दृष्टं। प्रत्युदाहरणत्वेन अपथो देशः अपथं वर्तते इति तत्र अन्यद् प्रत्युदाहरणद्वयमपि दृष्टम्। एवञ्च समासान्तप्रकरणम् अस्माकं गतपाठे समाप्तिं गतम्। इतः परं वयम् अग्रिमं प्रकरणं प्रविशन्तः स्मः। अग्रिमं प्रकरणं भवति अलुक् समासप्रकरणम् इति। ग्रन्थकारः अथालुक् समासप्रकरणम् इत्युक्त्वा प्रकरणस्यास्य आरम्भम् अस्ति कुर्वन्। अत्र अस्मिन् अलुक् समासप्रकरणे विशेषेण तत्र अलुक् व्यवस्था वक्ष्यते। तत्र न लुक् अलुक् इति अस्माभिः तत्र सुपोधातुप्रातिपदिकयोः इति यत् सूत्रं तेन सूत्रेण काचित् लोपव्यवस्था समासे पठिता। तत्र लौकिकविग्रहः, ततः अलौकिकविग्रहः, ततः समासः, ततः प्रातिपदिकसंज्ञा, ततः सुब्लुक् इति कथयामः खलु वयं, सुब्लुक् इति। सः सुब्लुक् अत्र न नाम न लुक् अलुक् इति। अतः अत्र अस्माभिः सुबलुक् पठिष्यते, अर्थात् सुपः अलुक् सुबलुक् इति। एतावता तु सुब्लुक् पठितः, एतावता सुपः लुक् पठितः। इदानीं सुपः अलुकं पठामः। अस्तु, विशिष्टाः व्यवस्थाः अस्मिन् प्रकरणे अस्माभिः ज्ञास्यन्ते। उपान्तिमम् इदं प्रकरणं भवति अस्माकं समासप्रपञ्चस्य। इतः परम् अन्तिमं प्रकरणं समासाश्रयविधिप्रकरणं पठिष्यते। भवतु तर्हि अत्र आदौ अधिकारसूत्रम् उच्यते। अधिकारसूत्रं प्रथमम् एव भवति। अलुक् प्रकरणम् इदं षष्ठाध्यायस्य तृतीयपादे भवति इति वयं जानीमः। अतः तत्रैव प्रथमं यत् सूत्रं वर्तते अलुगुत्तरपदे इति, तद्विषये
इदानीम् अस्माभिः पठनीयम् अस्ति। अधिकारसूत्रं भवति। तत्र सूत्रे द्वे पदे भवतः अलुक् इति एकं पदं भवति, उत्तरपदे इति पदान्तरं भवति। अलुक् इति प्रथमाविभक्तेः एकवचनं भवति, उत्तरपदे इति सप्तमीविभक्तेः एकवचनं भवति। तत्र न लुक् अलुक् न तत्पुरुषसमासः भवति। क्व अलुक् इति इत्येतस्मिन् प्रथमे पदे। समीचीनम्। अस्तु, व्याख्या किं कथयन्नस्ति तत् पश्यामः। अथालुक् समासो निरूप्यते। अथ इति आरम्भार्थे प्रयुज्यमानम् अव्ययम् अथवा मङ्गलार्थे प्रयुज्यमानम् अव्ययम् अलुगुत्तरपदे इति कथयति अग्रे। नायं विधिः, अयं विधिः नास्ति, अयम् अधिकारः वर्तते। नाम विधिसूत्रम् इदं नास्ति। उत्तरपदे अलुक् इति भवन्तः तत्र यत्र क्वापि उत्तरपदं परतः पश्यन्ति तत्र ततः प्राग् यः वर्तते तस्य अलुकं मा अवगच्छन्तु। तस्य अलुक् भवति इति एतेन सूत्रेण निर्णयं न कुर्वन्तु। यतः ततः यदि भवन्तः करिष्यन्ति तर्हि किं स्यात् इति कथयति अग्रे। राजपुरुष इत्यादौ अतिप्रसङ्गात् इति। नाम यदि अयम् अपि विधिः स्यात्, कः अलुगुत्तरपदे इति सूत्रमपि यदि विधिसूत्रत्वेन परिगण्येत तर्हि राजपुरुषः इत्यादिषु तत्र पूर्वं यः वर्तते सुप् तस्यापि अलुक् स्यात्। राजन् ङस् पुरुष सु, तर्हि उत्तरपदम् अस्ति परतः पुरुष, पूर्वं तत्र राजन् इत्यस्य सुप् वर्तते ङस्, तत्र सुपो धातु प्रातिपदिकयोः इत्यनेन सुप् लुक् प्राप्तः स्यात्। परन्तु एतेन तस्य बाधः स्यात्। यदि विधिसूत्रत्वम् अस्य अस्माभिः परिगण्येत तर्हि तस्य अलुकि सति राजपुरुषः इति प्रयोगः न स्यात्। तर्हि राजन् ङस् इत्यवस्थायां राज्ञस् एतावत् पर्यन्तं, नाम यथा षष्ठीविभक्तेः एकवचने स्वतन्त्रस्य राजन् शब्दस्य कः प्रयोगः भवति, राज्ञः इति प्रयोगः भवति। अतः अत्रापि सुपः तत्र श्रवणं स्यात्। अन्याः अपि प्रक्रियाः यथावत् प्रवर्तेरन्। अतः राज्ञस् पुरुषः, पुनः राज्ञस् इत्यत्र स यः वर्तते ङस् इति प्रत्ययस्य तस्य रुत्वं विसर्गः स्यात्। तर्हि समासे प्रयोगः अत्र कथं श्रूयेत? राज्ञः पुरुषः, राज्ञः पुरुषः इत्येव तत्र समस्तपदमपि स्यात्, यत्तु अनिष्टं स्यात्। राज्ञः पुरुषः इति प्रयोगः नापेक्षितः, प्रयोगः अपेक्षितः राजपुरुषः इत्येव। अतः अलुगुत्तरपदे इत्यस्य इति सूत्रं विधिसूत्रं नास्ति, इति सूत्रम् अधिकारसूत्रं वर्तते। यदि अस्यापि विधिसूत्रत्वं तत्र अस्माभिः अवगम्येत अथवा प्रतिज्ञायेत तर्हि तत्र राजपुरुष इत्यादौ अपि तत्र अतिप्रसङ्गः स्यात्। नाम अनपेक्षितः प्रसङ्गः स्यात्। नाम अनपेक्षिता प्रवृत्तिः अस्य सूत्रस्य स्यात्, अनिष्टता च प्रसरेत् इति एकं कारणम् अग्रे उक्तवान्। पञ्चम्याः स्तोकादिभ्यः इत्यारम्भाच्च इति। नाम अग्रिममेव सूत्रं वर्तते, अलुक् प्रत्ययविधायकं सूत्रं, द्वितीयमेव सूत्रम् अस्माभिः अधुनैव अचिरेण एव पठिष्यते। यदि तत्र अलुगुत्तरपदे इति सूत्रं विधिसूत्रं स्यात् तर्हि किं पञ्चम्याः स्तोकादिभ्यः इति सूत्रस्य आरम्भेन, तर्हि एते आरम्भाः व्यर्थाः खलु। कुतः? अलुगुत्तरपदे इत्यनेनैव तत्र पञ्चम्याः तत्र स्तोकादिभ्यः विहिता या पञ्चमी वर्तते तस्याः पञ्चम्याः उत्तरपदे परतः अलुक्, अलुगुत्तरपदे इत्यनेन एव सूत्रेण खलु कर्तुं शक्यते। अतः पञ्चम्याः स्तोकादिभ्यः इति अग्रे
पठिष्यमाणानि यानि सूत्राणि वर्तन्ते तेषां सूत्राणां किं प्रयोजनं तर्हि इति चेत् पञ्चम्यास्तोकादिभ्यः इत्याद्यारम्भात् नाम इति तत्र इत्यादि इति आदि इति आदीनाम् आरम्भानां तत्र इत्यादीनाम् आरम्भानां तत्र वाक्यस्य अस्यां पङ्क्तौ अस्मिन् पदे आदिशब्दः यः गृहीतः तेन आदि इति शब्देन अग्रे विद्यमानानि सूत्राणि अपि अस्माभिः ज्ञातव्यानि। अतः विशिष्य तत्र अलुक् विधायकानि सूत्राणि पञ्चम्याः स्तोकादिभ्यः इत्यतः अग्रे उच्यमानानि सन्ति खलु। अतः तानि विशेषेण विधिसूत्राणि अग्रे उच्यमानानि सन्ति इति कृत्वा तेन ज्ञायते यत् इदं सूत्रं न विधिसूत्रम् अपि तु अधिकारसूत्रं वर्तते। अन्यथा एतेनैव सिद्धे तेषां सूत्राणां वैयर्थ्यं खलु स्यात् पञ्चम्याः स्तोकादिभ्यः इत्यादीनाम्। अतः उक्तवान् यत् इदं विधिसूत्रं नास्ति अपि तु अधिकारसूत्रम् इदं भवति इति। अग्रे कथयति किन्तु पदद्वयम् अधिक्रियते नाम इदं पदद्वयमपि अलुक् इत्यपि तत्र अधिकारत्वेन प्रवर्तते, उत्तरपदे इत्यपि अधिकारत्वेन प्रवर्तते। यद्यपि आहत्य समग्रमपि सूत्रम् अधिकारसूत्रमेव, परन्तु पदद्वयम् अपि अधिक्रियते इत्यत्र एतस्य वचनस्य व्याख्यातुः अभिप्रायः कः इति चेत् अत्र समानं तत्र सीमानं यावत् एतद् अधिकारद्वयं न गच्छति। तत्र प्रथमं पदं यद् वर्तते अलुक् तस्य अधिकारः तत्र अग्रे 20 वा 23 वा 23 वा सूत्राणि यावदेव गच्छति। उत्तरपदे इत्यस्य अधिकारस्तु पादान्तं गच्छति। अतः उभयोः अधिकारः पादान्तं गच्छति इति न। तत्र अलुक् इति अधिकारः तत्र क्व यावत् अस्ति तद् वक्ष्यते। कथयति अस्य कियत्पर्यन्तम् अनुवृत्तिः इत्यतः आह नाम अस्य सूत्रस्य अस्मिन् सूत्रे विद्यमानानां पदानां कियत्पर्यन्तं नाम क्व यावत् अत्र अनुवर्तनम् अस्ति नाम अधिकारः अस्य अग्रे गच्छति इति तत्र मूले एव स्पष्टीकुर्वन् ग्रन्थकारः कथयति। किं कथयति अलुगधिकारः प्रागानङः इति मूले उक्तं खलु। तर्हि प्रकृते पश्यन्तु अलुगुत्तरपदे इत्यस्मिन् सूत्रे प्रथमं यत् सूत्रं वर्तते तत्रापि विद्यमानं यत् प्रथमं पदं वर्तते अलुक् इति तस्य अधिकारः प्रागानङः अर्थात् आनङ्-ऋतो द्वन्द्वे इति अस्मिन्नेव पादे 25तमं सूत्रं भवति। अतः 25तमं सूत्रं तच्च सूत्रम् अस्माभिः द्वन्द्वप्रकरणे पठितमिति भवन्तः स्मरन्ति जानन्ति च। आनङ्-ऋतो द्वन्द्वे मातापितरौ इत्यादीनि रूपाणि तत्र अस्माभिः साधितानि आसन्। सैद्धान्तिकः विचारः अपि तत्र सूक्ष्मतया अस्माभिः चर्चितः आसीत्। समीचीनम्। अतः आनङ्-ऋतो द्वन्द्वे इति सूत्रं यावत् अयम् अधिकारः भवति इति। तर्हि तत्सूत्रं 25तमं सूत्रं भवति। समीचीनम्। अतः तावत् पर्यन्तमेव अत्र अलुक् इत्यस्य अधिकारः अस्ति। भवतां पुरतः अष्टाध्यायी अस्ति अथवा भवतां कण्ठे अस्ति अथवा मनसि अस्ति। अतः इतः परं विद्यमानानि यानि सूत्राणि तानि सकृद् एकवारं यदि भवन्तः पश्यन्ति तर्हि एकवारं तत्र सूक्ष्मतया कश्चन परिचयः प्राप्तः भवति। आम् इतः परम् अलुक् इत्यस्य अधिकारः वर्तते इति। क्रमेण वयं तु अस्मिन् प्रकरणे पठिष्यामः एव, अतः नास्ति चिन्ता। भवतु। कथयति उत्तरपदेति षष्ठस्य तृतीये पादे आद्यम् इदं सूत्रं। समीचीनं। तत्र मूले उक्तम् उत्तरपदेति उत्तरपदाधिकारस्तु आपादपरिसमाप्तेः
इति। नाम उत्तरपदे द्वितीयं यत् पदं वर्तते सूत्रे तस्य अधिकारः तु पादस्य अन्तं यावत् गच्छति इत्यर्थः। समीचीनं। तर्हि किं कथयति उत्तरपदे इति षष्ठस्य तृतीयपादे आद्यम् इदं सूत्रं। समीचीनम्। इतः उत्तरम् एतत्पादपरिसमाप्तिपर्यन्तम् उत्तरपदाधिकारः इत्यर्थः। समीचीनं। तर्हि अग्रे यानि 25 सूत्राणि वर्तन्ते तत्र उत्तरपदे इत्यस्य अधिकारः अपि अस्ति। यथा अलुक् इत्यस्य वर्तते तथा उत्तरपदे इत्यस्यापि अधिकारः वर्तते। परन्तु उत्तरपदे इत्यस्य अधिकारः तत्र आनङ्कृतो द्वन्द्वे इति सूत्रं यावदेव नास्ति, परन्तु षष्ठाध्यायस्य अन्तिमं यावत् आन्तं यावत् अस्य अधिकारः भवति। सम्प्रसारणस्य इति एकं सूत्रम् अन्तिमं सूत्रं भवति। तत्र 1970तमं सूत्रं तद्भवति 169 अन्तिमं सम्प्रसारणस्य तावत् पर्यन्तम् अलुगुत्तरपदे इत्यस्य अधिकारः गच्छति। परन्तु अलुक् इत्यस्य अधिकारस्तु आनङ्कृतो द्वन्द्वे एतावत् पर्यन्तम् एव अस्ति। 25 आहत्य 25 अपि न 24 सूत्राणि इमानि भवन्ति यत्र तत्र अलुक् इति प्रवर्तते। ततः परम् अलुकः प्रसङ्गः नास्ति। ततः परम् उत्तरपदे परतः विशिष्टानि कानिचन कार्याणि उक्तानि भवन्ति। समीचीनम्। अपि च आनङ्कृतो द्वन्द्वे इत्यपि तत्र अलुगधिकारेणान्तर्भवति। ततः प्राक् इत्युक्तम्। अतः तत्र बुद्धिं कुर्वन्तु। आनङ्कृतो द्वन्द्वे इत्यपि अलुक् इत्यस्य अधिकारे तस्य अन्तर्भावः नास्ति। अतः ततः प्राक् इति उक्तं, न तु आनङ्कृतो द्वन्द्वे इति सूत्रमपि मेलयित्वा न। सः अलुक् इत्यस्य अधिकारात् बहिर्भूतः विषयः आनङ्कृतो द्वन्द्वे इति। आम्, उत्तरपदे इत्यस्य तु अधिकारः अस्ति एव। समीचीनम्। अग्रे कथयति अत्र उत्तरपदाधिकारनियमे भाष्यम् एव प्रमाणं। नाम उत्तरपदे इति अधिकारः तत्र पादान्तं यावत् गच्छति इत्यत्र का युक्तिः, किं प्रमाणम् इति चेत् यद्यपि स्वयं पठित्वापि ज्ञास्यते। कुतः? यतः सर्वाणि अपि कार्याणि तत्र उत्तरपदम् आश्रित्य एव प्रवर्तन्ते इति कृत्वा तत्र सर्वत्रापि उत्तरपदे इत्यस्य अधिकारस्य व्याप्तिः वर्तते। आम्, परन्तु तत्र भाष्यं परमं प्रमाणम् अस्माकं वैयाकरणानाम्। अतः भाष्ये उक्तत्वात् अत्र उत्तरपदे इति अधिकारः पादान्तम् अवगन्तव्यः, पादान्तं यावत् अवगन्तव्यः इति भाष्यमेव तत्र प्रमाणं भवति इति व्याख्यात्रा उक्तं। समीचीनम्। अस्तु तावत्। अग्रे किं कथयति तत् पश्यामः। इति एतावान् विशेषः अलुगुत्तरपदे इत्यस्मिन् सूत्रे वर्तते। अधिकारसूत्रम् इदम्। अस्तु, तर्हि अस्य अर्थः सुष्ठु बुद्धौ स्थापनीयः। अग्रिमाश्च व्यवस्थाः अत्र पठनीयाः, ज्ञातव्याः। अग्रिमं सूत्रं भवति पञ्चम्यास्तोकादिभ्यः इति पदच्छेदः। पञ्चम्याः इति तत्र षष्ठीविभक्तेः एकवचनं भवति। स्तोकादिभ्यः इति पञ्चमी विभक्तेः बहुवचनं भवति। स्तोकादिभ्यः इत्यस्य विग्रहः कर्तव्यः। स्तोकः आदिः येषां ते स्तोकादयः तेभ्यः स्तोकादिभ्यः इति अलुगुत्तरपदे इत्यस्य अनुवर्तनं भवति, अथवा अयम् अधिकारः अत्र वर्तते। व्याख्याता किं कथयति? व्याख्याता तत्र मूले यः सूत्रार्थः उक्तः तत् सूत्रार्थम् इङ्गितीकुर्वन्नस्ति एभ्य इति इत्युक्त्वा। अतः मूले पश्यन्तु, एभ्यः
एभ्यः केभ्यः स्तोकादिभ्यः स्तोकादिगणः कश्चन पाणिनिना सूत्रत्वेनैव पठितः वर्तते। पृथक्तया गणपाठः न, परन्तु सूत्रे एव कस्मिंश्चित् सूत्रे एव तत्र केषाञ्चन शब्दानां तत्र पाठः कृतः वर्तते। तत्र अस्माभिः विभक्त्यर्थप्रकरणे सूत्रं पठितं स्तोकान्तिकदूरार्थकृच्छ्राणि तेन इति। अतः तत्र स्तोक अन्तिक दूर कृच्छ्र एते ये शब्दाः पठिताः सन्ति ते शब्दाः स्तोकादयः भवन्ति इति। पृथक्तया स्तोकादिगणस्य पाठः गणपाठे नास्ति। अतः स्तोकादिभ्यः इति पदं श्रुत्वा ओह स्तोकादिः कश्चन गणः गणपाठे स्यात्, अतः गणपाठे गत्वा वयम् अस्य अन्वेषणं कुर्मः, पश्यामः तत्र कति सन्ति शब्दाः इति तु न। अतः अत्र स्तोकान्तिकदूरार्थकृच्छ्राणि तेन इति विभक्त्यर्थप्रकरणेन, परन्तु तत्पुरुषसमासप्रकरणे अस्माभिः इदं सूत्रं पठितम् आसीत्। एतेषां क्तान्तेन तत्र समासव्यवस्था पठिता आसीत्। अतः एते तत्र स्तोकादयः भवन्ति। तत्र वक्ष्यमाणः अलुक् अपि अस्माभिः स्मृतः आसीत्, अयमेव अलुक्, परन्तु विशेषेण तु अधुना पठ्यमानम् अस्ति। अस्तु, तर्हि सूत्रार्थं पश्यन्तु। मूले किमुक्तम्? एभ्यः पञ्चम्याः अलुक् स्यात् उत्तरपदे। एभ्यः केभ्यः नाम स्तोकादिगणे तत्र पठिताः सन्ति ये शब्दाः स्तोकान्तिकदूरार्थकृच्छ्रादयः तेभ्यः पञ्चम्याः अलुक् भवति। अलुक् स्यात् कदा? उत्तरपदे परतः, नाम उत्तरपदं यदा परतः भवति तदा। समीचीनं। पञ्चम्याः अलुक् भविष्यति। पञ्चमी विभक्तिः का भवति इति वयं जानीमः। ङसि भ्यां भ्यस् इति अस्ति पञ्चमी। पञ्चमी अर्थात् ङसि भ्यां भ्यस् इति। तर्हि अस्याः अलुक् भवति। तत्रापि अस्माभिः विशेषेण अग्रे सिद्धान्तः पठिष्यते। अत्रापि एकवचने विद्यमाना या विभक्तिः तस्याः एव अलुक्, द्विवचने विद्यमाना विभक्तिः या भ्याम् अपि च या भ्यस् तस्याः अत्र लुक् न। तत्सः विशेषः व्याख्यायां पठिष्यते। भवतु। उदाहरणं दीयते। स्तोकान्मुक्तः। अस्तु, व्याख्याता अधः किमपि कथयन्नस्ति, तदनुसारमेव गच्छामः। स्तोकादिभ्यः परा या सप्तमी, परा या पञ्चमी, तस्याः सुपोधातु प्रातिपदिकयोः इति लुङ् न स्यात् इत्यर्थः। नाम सूत्रार्थः यः मूले उक्तः तं सूत्रार्थं सरलीकृत्य कथितवान्। यद्यपि मूले अपि सरलम् एव अस्ति, येन एतावता समासप्रकरणं सम्यक्तया श्रुत्वा पठितं तस्य कृते तु अत्र क्लेशः एव नास्ति, सः तु अत्र साधयितुं शक्नोति एव। एवं खलु? अतः तत्र नाम सुपः लुक् न भवति इति सूत्रार्थः सरलतया बोधितः। तत्र मूले किमुक्तं? सूत्रार्थे अन्ते उत्तरपदे इत्युक्तम्। अतः तत्र उच्यते उत्तरशब्दः समासचरमावयवे रूढः इति। नाम उत्तरपदे इति यः अधिकारः आयाति तत्र उत्तर इति शब्देन चरमावयवः नाम समासस्य चरमावयवः, चरमः नाम अन्तिमः, अवयवः नाम तस्य अङ्गं, नाम समासस्य अन्तिमं पदभूतं यद् अङ्गं वर्तते अथवा अन्तिमं यत् पदं वर्तते तदेव अत्र उत्तरपदेन गृह्यते। अतः उत्तरशब्दस्य अत्र अन्तिमार्थः अवगन्तव्यः। कुतः अग्रे कथयति। रूढः नाम रूढः नाम तथा व्यवहारः वर्तते वैयाकरणानां। तत्र युक्तिः अपि वर्तते। का? पदे इत्येव सिद्धे उत्तरग्रहणात् इति। अन्तिमं पदमेव खलु अपेक्षितम्, अथवा परतः किमपि एकं पदमेव खलु अपेक्षितं। ततः प्राग् विद्यमानस्य एव तत्र अलुक् इति खलु अपेक्षितम्। अतः किमर्थम् उत्तरपदे इति उच्येत? अलुक् पदे एतावद् उच्यते यदि तदापि परतः एकं पदं लप्स्यते ततः पूर्वं विद्यमानस्य अलुक् भविष्यति।
न वा? अतः पदे इत्यनेन एव सिद्धे सप्तमी अस्ति तत्र तस्मिन् इति परिभाषायाः उपस्थितेः पदे इति एतावता एव सिद्धे तत्र अलुकः प्रवृत्तिः भवितुमर्हति खलु। तथापि उत्तर इति ग्रहणं कुतः क्रियते? उत्तरपदे इति कुतः उच्यते? अतः तदेव उत्तरग्रहणम् एव ज्ञापयति यत् अत्र तत्र अलुक इत्यादिविधानवेलायां तत्र अन्तिमम् एव पदं परतः समासस्य अपेक्षितं। मध्यस्थं किमपि पदं तत्र परतः यदि भवति ततः प्राक्तनस्य अलुक् अथवा अन्यद्विधानम् अस्मिन् अध्याये अस्मिन् पादे यद् उक्तं तन्न भवतु। नाम अन्तिमं पदं यथा समासे यद्भवति तस्मिन् परतः एव तत्र अलुगादयः व्यवस्थाः ज्ञातव्याः इति काचिद् युक्तिः व्याख्यात्रा प्रदर्शिता। समीचीनम्, अस्तु। इदानीम् उदाहरणे प्रवेशः। उदाहरणमस्ति स्तोकान्मुक्तः इति। तर्हि स्तोकात् मुक्तः इति लौकिकविग्रहः। तत्र स्तोक ङसि मुक्त सु इति अलौकिकविग्रहः। तत्र स्तोकान्तिकदूरार्थकृच्छ्राणिक्तेन इति यत् सूत्रम् अस्माभिः पठितं पञ्चमी तत्पुरुषप्रकरणे, तेन सूत्रेण समासः प्रातिपदिकसंज्ञा सुब्लुकः प्राप्तिः। अतः तस्यां प्राप्तौ सत्यामेव अत्र पञ्चम्याः स्तोकादिभ्यः इत्यनेन पञ्चम्याः अलुक् भवति। ङसि इति या विभक्तिः वर्तते तस्याः अलुक् भवति। मुक्त इत्यस्मात् या विभक्तिः सु इति स्वरूपिणी विभक्तिः तस्यास्तु लोपः भवति। अर्थात् सु इति प्रत्ययस्य तु लोपः भवति, तस्य विषये नास्ति चिन्ता। परन्तु ङसि या पञ्चमी अत्र वर्तते तस्याः लुक् न भवति, तस्यास्तु अलुगेव भवति इति। समीचीनं। तर्हि रामात् इत्यत्र या प्रक्रिया सैव प्रक्रिया अत्रापि सम्पद्यते ङसि परतः। ङसिञ्यो स्मात् स्मिनौ नैव तन्न भिन्नं सूत्रमस्ति खलु। टाङसिङसामिनात् स्याः इत्यनेन तत्र आदादेशे सति अन्या सर्वापि प्रक्रिया रामात् इति वद्भवति। स्तोकात् इति आयाति, अतः स्तोकात् मुक्तः इति लभ्यते। ततः तत्र यरोनुनासिकेनुनासिको वा इत्यनेन अनुनासिकत्वविधाने स्तोकान्मुक्तः इति तत्र प्रयोगः लभ्यते। एवञ्च तत्र समासः अत्र अस्ति। स्तोकान्मुक्तः इति दृष्ट्वा पृथक् इदं पदम् इति तु भ्रमः न कर्तव्यः। प्रकृते समासः अस्ति इत्येव तत्र बुद्धौ अस्माभिः स्थापनीयम्। अग्रे कथयति एवम् अल्पान्मुक्तः इति। नाम स्तोकान्तिकदूरार्थ तत्र अर्थग्रहणं कृतं खलु। अतः एतेषाम् अर्थे ये अन्ये शब्दाः वर्तन्ते, नाम स्तोकादिगणे पठिताः सन्ति ये शब्दाः, ते एव शब्दाः न, तेषु अर्थेषु ये अन्येपि शब्दाः प्रयुक्ताः भवन्ति तेभ्यः अपि एषा व्यवस्था ज्ञातव्या। अतः स्तोकान्मुक्तः इति यथा तद्वत् अल्पान्मुक्तः इत्यपि इति व्याख्याता स्मारितवान् अर्थग्रहणस्य प्रयोजनं। ततः अग्रे तदेव विषयः अस्माभिः उक्तः एव, स्तोकान्तिकदूरार्थकृच्छ्राणिक्तेन इति समासः। अत्र पञ्चम्याः अलुकु इत्यपि अस्माभिः चर्चितम्। अग्रे कथयति एवमिति मूले द्रष्टव्यम्। एवम् अर्थात् किम्? एवम् अन्तिकार्थदूरार्थकृच्छ्रेभ्यः इति। नाम तत्र अन्तिकार्थाः सन्ति ये शब्दाः, दूरार्थाः च ये सन्ति शब्दाः, कृच्छ्रार्थाश्च ये सन्ति शब्दाः, तदेव स्तोकान्तिकदूरार्थकृच्छ्राणिक्तेन इत्यत्र ये पठिताः तत्र स्तोकादयः शब्दाः,
तेभ्यः अपि पञ्चम्याः अलुक् ज्ञातव्यः। अतः क्रमशः इतोपि कानि उदाहरणानि लप्स्यन्ते इति चेत् कथयति व्याख्याता। आदिपदेन तत्र एवं स्तोकान्तिकदूरार्थकृच्छ्रेभ्यः आदिपदेन समासविधौ गृहीतानाम् अन्तिकादीनां ग्रहणादिति भावः। आदिपदं कुत्र पठितम्? एभ्यः पञ्चम्याः अलुक् स्यात् उत्तरपदे स्तोकान्मुक्तः एवम् अन्तिकदूरार्थकृच्छ्रेभ्यः। तत्र आदिपदेन समासविधौ गृहीतानाम् अन्तिकादीनां ग्रहणादिति भावः। परन्तु आदिपदं कुत्र पठितवान् मूले? एभ्यः पञ्चम्याः अथवा आदिः यत्पदं वर्तते किं? स्तोकान्तिकदूरार्थकृच्छ्राणि। सत्यं सूत्रे एव अस्ति। अहमेव भ्रान्तः। पश्यन्तु, सूत्रे एव अस्ति। पञ्चम्याः स्तोकादिभ्यः, स्तोकः आदिः येषाम् इति विग्रहः कृतः खलु अस्माभिः। अतः सः तेन आदिपदेन इत्यर्थः। अस्तु, आदिपदेन समासविधौ गृहीतानाम् अन्तिकादीनां ग्रहणादिति भावः। अतः अन्तिकादीनां ग्रहणं तत्र भवति इति अर्थः इति भावः। समीचीनम्। अतः अन्तिकादागतः, अभ्यासादागतः, दूरादागतः, विप्रकृष्टादागतः, कृच्छ्रादागतः इति इमानि अपि रूपाणि सिद्ध्यन्ति इति। अन्तिकशब्दस्तु तत्र पठितः एव स्तोकादिषु। तदर्थपरकः अभ्यासशब्दः अपि गृहीतुं शक्यते। दूरशब्दस्तु साक्षादेव पठितः। दूरशब्दस्य अर्थे यः अन्यः शब्दः वर्तते विप्रकृष्ट इति शब्दः, सः अपि अत्र गृहीतुं शक्यते शब्दः। अतः कृच्छ्रादागतः इत्यपि वक्तुं शक्यते। तर्हि अन्तिकादागतः नाम समीपादागतः इत्यर्थः। अलुक् भवति पञ्चम्याः। अभ्यासादागतः इति चेत् समीपादागतः इत्येव अर्थः। पञ्चम्याः अलुक् भवति। दूरादागतः अर्थात् तत्र दूरप्रदेशात्, दूरस्थानादागतः इत्यर्थः। अत्रापि पञ्चम्याः अलुक्। विप्रकृष्टादागतः इति चेत् दूरादागतः इत्येव अर्थः। कृच्छ्रादागतः इति चेत् क्लेशादागतः इत्यर्थः। अतः इमानि अपि तत्र रूपाणि अस्माभिः भवन्ति साधनीयानि। भवतु। अग्रे इदानीं प्रत्युदाहरणविचारचर्चा क्रियते। तत्र कथयन्नस्ति, व्याख्याता कथयन्नस्ति निस्तोक इति। अस्तु, नाम प्रत्युदाहरणे मूले या चर्चा अस्ति तत्र प्रवेशः क्रियमाणः अस्ति मया इत्यर्थः। अस्तु, तर्हि मूलमेव दृष्ट्वा आगच्छामः। किम् उक्तम्? उत्तरपदे किम् इत्युच्यते। नाम उत्तरपदे इति अधिकारः यः आयाति सः कुतः? तस्य का अपेक्षा? तर्हि अपेक्षा तु अस्माभिः साक्षात् ज्ञाता एव वर्तते। नाम उत्तरपदे परतः इदं कार्यम् अलुक् इति। यदि उत्तरपदं परतः नास्ति तदा अयम् अलुक् न, अथवा एते स्तोकादयः स्वयमेव उत्तरपदत्वेन यदि सन्ति तदा अपि इदं कार्यं न भवति। अतः तदर्थम् उक्तं निष्क्रान्तः स्तोकात् निस्तोकः इति। कथयति निरादयः क्रान्ताद्यर्थे पञ्चम्या इति समासः। एवं खलु? निष्क्रान्तः स्तोकात् इति लौकिकविग्रहः। अलौकिकविग्रहः निर्स्तोक ङसि। समीचीनम्। अत्यादयः क्रान्ताद्यर्थे पञ्चम्या इत्यनेन समासः प्रातिपदिकसंज्ञा सुबुलुक्। निर्स्तोक कथयति अग्रे, अत्र स्तोकशब्दस्य उत्तरपदपरकत्वाभावात् पञ्चम्याः अलुङ् न। अत्र स्तोकादिगणपठितः शब्दः स्तोकः अस्ति, अङ्गीकुर्मः, परन्तु तस्मात् परे किमपि पदं नास्ति। उत्तरपदपरकत्वम् अस्य स्तोकशब्दस्य नास्ति। यथा स्तोकान्मुक्तः इत्यत्र भवति स्म, तत्र स्तोकात् शब्दात् परः मुक्त इति शब्दः अस्ति, परन्तु
अत्र तु स्तोक् इति शब्दात् परे कोऽपि नास्ति। स्तोक् इति शब्दः स्तोकात् इति पदं स्वयमेव अन्तिमं पदम् अस्ति। अतः अत्र पञ्चम्याः अलुक् न भवति। समीचीनं। पञ्चमी तत्र तिष्ठत्येव, क्षन्तव्यः, पञ्चम्याः अलुक् न भवति, पञ्चम्याः लुक् भवति। नाम पञ्चमी ततः गच्छत्येव। अतः निस्तोकः इति शब्दः तत्र इति पदं तत्र निर्मितं भवति। अग्रिमां प्रक्रियां भवन्तः जानन्ति। निस्तोक इत्यत्र निर इत्यत्र रेफस्य विसर्गः, विसर्गस्य सत्वं निस्तोक इति, ततः सुप्रत्ययः सस्य रुत्ते विसर्गे सति निस्तोकः इति सिद्ध्यति इत्यर्थः। समीचीनम्। अग्रे कथयति, स्तोकान्मुक्तः इत्यादौ समासप्रयोजनं तु समासस्वरः। एवं किल। तत्र जिज्ञासा भवत्येव खलु, किमर्थं पञ्चम्याः अलुक् कर्तव्यः? तत्र स्तोकात् मुक्तः समासाभावे अपि, समासस्य अभावे अपि संहितावशात् सन्धिकार्यं कुर्मः। यरोनुनासिके एनुनासिको वा इत्यनेन तत्र न स्तकारस्य नकारः लप्स्यते एव। अतः स्तोकान्मुक्तः इति समासं विनापि तत्र सः प्रयोगः प्राप्तः एव भवति खलु। अतः किमर्थं तत्र समासः विधातव्यः? समासं तत्र अलुकं विधाय तत्र समासः अस्ति इति तत्र एतेन उच्यते खलु, स्तोकान्तिकदूरार्थकृच्छ्राणिक्तेन इत्यत्र समासे सति तत्र अलुक् किमर्थं कर्तव्यः? अतः तस्य प्रयोजनं भवति समासस्वरः इति। समासस्वरः प्रकृते तु अस्माभिः स्वरप्रकरणे ज्ञास्यते। तेन नाम समासे सत्येव अत्र विशिष्टः स्वरः यः अपेक्षितः सः भवति इति। सः उदात्तो वा अनुदात्तो वा स्वरितो वा इति स्वरप्रकरणे वयं विशेषेण पठिष्यामः। अतः समासस्वरः अत्र नाम समाससम्बद्धः स्वरः अत्र तदा एव भविष्यति, तदा एव आगमिष्यति यदा तत्र समाससम्बद्धः कश्चन स्वरः अस्माभिः, यदा अत्र समासः अस्माभिः करिष्यते। अन्यथा समाससम्बद्धः स्वरः अत्र नागमिष्यति। समीचीनम्। अन्यथा अलुकि सति अपि तत्र स्तोकान्मुक्तः इत्यादीनि उदाहरणानि प्राप्यन्ते साधारणसन्धिवशादपि। परन्तु अलुकि सत्येव समासः अपेक्षितः, अलुकपेक्षितः इति तु अस्ति एव, पुनः अलुकि सति समासः अपि अपेक्षितः इति चेत् तत्र समासस्वरः तत्र प्रयोजनं भवति। अस्तु, अन्यत् प्रयोजनं कथयति व्याख्याता किं? सर्वस्मात् स्तोकान्मुक्तः इति विशेषणयोगाभावाच्च इति। नाम तत्र सर्वस्मात् स्तोकान्मुक्तः इत्यत्र स्तोकान्मुक्तः इत्यत्र स्तोकान्मुक्तः इति समस्तपदे स्तोकान् इति पृथक् पदं मत्वा तस्य सर्वस्मात् इति विशेषणं यद्वर्तते तस्य प्रयोगं तत्र न कुर्याम इति। नाम स्तोकान्मुक्तः इत्यत्र स्तोकात् इति एकं पदं वर्तते, पृथक् पदं वर्तते, मुक्तः इति च पृथक् पदं वर्तते। अतः तत्र स्तोकात् इत्यस्य कृते सर्वस्मात् इति विशेषणदानं यथा न भवेत् तदर्थम् अपि अत्र समासस्य प्रयोजनम् अस्ति। सर्वस्मात् स्तोकात् मुक्तः इति अनिष्टः प्रयोगः। सर्वः स्तोकान्मुक्तः इत्येव तत्र विशेषणं कर्तव्यं यदि कर्तव्यं। कुतः? स्तोकान्मुक्तः इत्यत्र स्तोकात् इति पृथक् पदमेव नास्ति, समस्तपदम् अस्ति। अतः तत्र स्तोकात् इत्यस्मै पदाय पृथक्तया सर्वस्मात् इति विशेषणं न सुतरां युज्यते। समीचीनम्। अतः प्रकृते तत्र इदमपि एकं प्रयोजनं भवति। कथयति अग्रे, इति विशेषणयोगाभावात्
योगाभावश्च नाम विशेषणस्य नाम पृथक्तया अत्र स्तोकात् इत्यस्य पञ्चम्यन्तं मत्वा सर्वस्मात् इति विशेषणं नोपतिष्ठेत् तदपि अत्र एकं प्रयोजनं भवति। आम्, स्तोकान्मुक्तः इति आहत्य समग्रस्य विशेषणं भवितुमर्हति सर्वः अपि जनः स्तोकान्मुक्तः इति। परन्तु स्तोकान् इति तत्र समासस्य यत् पूर्वपदं वर्तते तस्य पार्थक्येन विशेषणं तत्र न भवतु, एतदर्थं तत्र समासः क्रियते। पार्थक्येन तस्य विशेषणं तत्र अनिष्टः प्रयोगः नापेक्षितः, अतः कृत्वा अपि अत्र समासविधानं भवति इत्यपि एकं प्रयोजनं भवति। समीचीनम्। इतोपि किमपि कथयति, किञ्च स्तोकान्मुक्तस्य नाम समासस्य इतोपि प्रयोजनं कथयन्नस्ति अत्र। अलुकः अपि कथयन्नस्ति, समासस्यापि कथयन्नस्ति। किञ्च स्तोकान्मुक्तस्य अपत्यं स्तौकान्मुक्तिः इत्यादौ समुदायात् तद्धितोत्पत्तिश्च इति। प्रकरणम् अस्माभिः अचिरेण पठिष्यते। तत्र स्तोकान्मुक्तस्य अपत्यं कश्चन अस्ति, सः वर्तते स्तोकान्मुक्तः। तस्य अपत्यं भवति स्तौकान्मुक्तिः। आदौ रूपसिद्धिमेव वदामि, सारल्याय भवतां तर्हि अत्र सिद्धान्तगतस्पष्टता भविष्यति। तत्र स्तोकान्मुक्त इति शब्दः भवति, तस्मात् अपत्यार्थे अत इञ् इत्यनेन सूत्रेण इञ् इति प्रत्ययः भवति। स्तोकान्मुक्त इञ् अस्ति इञ्, अतः तद्धितेष्वचामादेः इत्यनेन सूत्रेण आदिवृद्धिः भवति, अतः स्तौकान्मुक्त इति आयाति। स्तौकान्मुक्त इत्यवस्थायां स्तौकान्मुक्त इत्यवस्थायां यस्येति च इत्यनेन स्तौकान्मुक्त इत्यत्र वर्तते यः अकारः, तकारोत्तरवर्ती यः अकारः, तस्य लोपः भवति। अतः स्तौकान्मुक्ति, ततः सुप्रत्ययः सस्यरुत्वविसर्गे स्तौकान्मुक्तिः इति प्रयोगः सिद्धः भवति। समीचीनं। तर्हि कथयति, इत्यादौ समुदायात् तद्धितोत्पत्तिः। यदि अत्र समासः एव न स्यात्, स्तोकात् इति पृथक् पदं स्यात्, मुक्तः इति पृथक् पदं स्यात्, तर्हि तद्धितप्रत्ययः तर्हि स्तौकान्मुक्तिः इत्यस्य सिद्धिरेव न स्यात्। तर्हि तु मुक्त इति केवलात् तत्र अपत्यार्थः कश्चन प्रत्ययः स्यात्, न तु स्तौकान्मुक्त इत्यस्मात् स्यात्। स्तौकान्मुक्त इति शब्दः यदा आदौ तत्र अलुक् समासादिविधाय सिद्धः भवति, ततः परम् एव तत्र समग्रात् स्तोकान्मुक्त इति शब्दात् तद्धितप्रत्ययः भवितुम् अर्हति। समीचीनम्। अतः तदपि अत्र समासस्य अलुकश्च प्रयोजनं भवति इति बोधितवान् व्याख्याता अस्माकं कृते। समीचीनम्। अग्रे कथयति, स्तोकान्मुक्ताः द्विवचनम् अपि च बहुवचनं। स्तोकान्मुक्तः इति यद् उदाहरणम् अस्माभिः साधितं, तस्यैव उदाहरणस्य द्विवचने प्रयोगः भवति। स्तोकान्मुक्तौ न द्विवचने प्रयोगः यदि अस्माभिः चिन्त्येत तर्हि कथं स्यात्, स्तोकान्मुक्तौ, स्तोकान्मुक्ताः, रामशब्दस्य रूपाणि भवन्ति इति यथा तथा। कथयति, इति द्विवचनबहुवचनान्तैः न समासः। कुतः कथयति, अनभिधानात् इति भाष्ये स्पष्टम्। स्तोकान्मुक्तः इति मुक्तः एकवचने यदा भवति तदा एव तत्र समासः मन्तव्यः। क्व, केन, स्तोकान्तिकदूरार्थप्रच्छाणिक्तेन ततश्च अलुक्। द्विवचने तु समासः नास्ति, प्रयोगः भवति। स्तोकान्मुक्तौ, स्तोकान्मुक्ताः
इति प्रयोगः भवितुम् अर्हति। द्वौ जनौ स्तोकात् मुक्तौ अथवा स्तोकान् मुक्तौ सामान्यं संहितामादाय तत्र सन्धिकार्यत्वात् भवितुम् अर्हति, परन्तु समासः न भवति। कुतः अनभिधानात् इति भाष्ये स्पष्टं। नाम समास युक्तस्य स्तोकान् मुक्तौ इति द्विवचने विद्यमानस्य अथवा समासयुक्तस्य स्तोकान् मुक्ताः इति बहुवचने विद्यमानस्य अभिधानं नास्ति, प्रयोगः नास्ति। अतः द्विवचनेन मुक्तौ इत्यनेन बहुवचनेन मुक्ताः इत्यनेन च स्तोकादीनां समासः न भवति, एकवचने एव भवति इति भाष्ये उक्तम् अस्ति। अतः समस्तप्रयोगत्वेन द्विवचने बहुवचने ग्रहणं न, परन्तु असमासावस्थापन्नयोः तु प्रयोगः भवितुम् अर्हति। अतः स्तोकात् मुक्तौ इत्यपि कथयितुं शक्नुमः, स्तोकात् मुक्ताः इत्यपि कथयितुं शक्नुमः, स्तोकान् मुक्तौ स्तोकान् मुक्ताः इत्यपि कथयितुं शक्नुमः, परन्तु तत्र समासः नास्ति इति एतावदेव विशेषः ज्ञातव्यः इति भाष्ये स्पष्टम् इति एतावान् एषः विचारः महाभाष्ये अस्ति स्पष्टः इति उच्यते। समीचीनम् इति एतावता पञ्चम्याः स्तोकादिभ्यः इति सूत्रगतः विचारः समाप्तिम् एति। इदानीम् अत्र वयं वार्तिकं पठामः। वार्तिकं भवति एवं: ब्राह्मणात् छंसिन उपसंख्यानम् इति। वार्तिकस्य पदच्छेदः आदौ द्रष्टव्यः। ब्राह्मणात् पञ्चमी विभक्तेः एकवचनं नैव अत्र ब्राह्मणात् छंसिनः एकक्षणं पञ्चम्याः ब्राह्मणात् छंसिनः इति एकमेव पदं वा इति अलुकं विधाय कथयति वा स्पष्टतार्थं कथयति वा इति एकक्षणं। ब्राह्मणात् छंसिन उपसंख्यानम् अस्तु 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 शास्त्राणि एतानि अस्तु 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 वदामि ब्राह्मणात् इति पञ्चमी विभक्तेः एकवचनं, शंसिनः इति अपि पञ्चमी विभक्तेः एकवचनं। सद्यः अवधारयन्तु, अग्रे अत्र बहुविधाः स्पष्टताः अपेक्षिताः सन्ति। उपसंख्यानं नाम तत्र प्रथमाविभक्तेः एकवचनं भवति, नाम एवं रीत्या वचनं कर्तव्यं। वस्तुतस्तु अर्थबोधनदृष्ट्या मया तत्र पृथक् पृथक्तया पञ्चमी विभक्तिः इति उक्तं। वस्तुतस्तु ब्राह्मणात् छंसि इति एकमेव पदं वर्तते। तत्र ब्राह्मणात् इति पञ्चम्याः अलुक् अस्माभिः एतेन वार्तिकेन द्वारा पठ्यमानं वर्तते। ब्राह्मणात् छंसि यथा स्तोकान् मुक्तः तद्वत् ब्राह्मणात् शंसि सन्धिकार्यत्वात् ब्राह्मणात् छंसि इति एकमेव पदं वर्तते। अतः ब्राह्मणात् छंसि इत्यस्मिन् पदे अपि तत्र ब्राह्मणात् इति यत् पञ्चम्यन्तं वर्तते तस्य पञ्चम्यन्तस्य अलुकः उपसंख्यानं कर्तव्यम् इति वार्तिकस्य अर्थः भवति। समीचीनं। विस्तरेण तु वयं पठिष्यामः। व्याख्याता कथम् अग्रे नयन् अस्ति, मूले ग्रन्थकारश्च किं कथयन् अस्ति इति वयं पठामः। अस्तु, व्याख्यानम् अनुसरामः। किं कथयति? पञ्चम्याः अलुकु इति शेषः नाम ब्राह्मणात् छंसिनः उपसंख्यानं नाम तत्र पञ्चम्याः अलुकः उपसंख्यानं कर्तव्यम् इति वार्तिकस्य अर्थः अवगन्तव्यः। इति शेषः नाम इति अवशिष्टः विषयः अत्र वार्तिके योजनीयः, योजयित्वा वार्तिकस्य अर्थः अवगन्तव्यः
अतः एषः तु विषयः स्पष्टः यत् ब्राह्मणात् छंसि इति प्रयोगः निर्मातव्यः वर्तते। तत्र ब्राह्मणात् इति या पञ्चमी श्रूयते तस्याः पञ्चम्याः अलुकु एतेन वार्तिकेन क्रियते। समीचीनं। समासः अस्ति अत्र, समासे एव उत्तरपदे परतः, उत्तरपदमत्र परतः शंसि इति भवत्येव। अस्तु अस्तु अस्तु, किं कथयति अग्रे पश्यामः। तत्र जिज्ञासाम् उत्पादयति व्याख्याता आदौ। ननु ब्राह्मणानि शंसति इत्यर्थे कथं पञ्चमी? मूले पश्यन्तु, विग्रहः उक्तः ब्राह्मणः विहितानि ब्राह्मणे विहितानि शस्त्राणि उपचारात् ब्राह्मणानि। एषा पङ्क्तिः अवगन्तव्या अस्ति अग्रे। भवन्तः क्व अवधानं कुर्वन्तु इति चेत् ब्राह्मणानि तानि शंसति इत्यत्र अवधानं कुर्वन्तु सद्यः मूले। नाम ब्राह्मणानि शंसति यः सः ब्राह्मणात् छंसि इति भवति। समीचीनं। तर्हि कथयति ननु तत्र विग्रहे का विभक्तिः श्रूयते? द्वितीया श्रूयते। ब्राह्मणानि शंसति, शंसति इत्यस्य क्रियापदस्य विषये अपि अत्र स्पष्टता कर्तव्या, अन्यथा अत्र कः विचारः प्रचलति अथवा उदाहरणस्य अर्थः कः इति पूर्णतया स्पष्टता न भवति। शंसति इति क्रियापदं शंसु इति धातोः सिद्धं भवति। बहुवादिकः धातुः शंसु इति धातुः, ततः शंसति इति क्रियापदं सिद्धं भवति। भवतु नाम सः धातुः कस्मिन् अर्थे? स्तुत्यर्थे। शंसु स्तुतौ इति उदित् धातुः। अतः तानि ब्राह्मणानि शंसति यः सः ब्राह्मणात् छंसिनः इति भवति। तर्हि विग्रहे तु ब्राह्मणानि शंसति इति द्वितीया श्रूयते, अथवा द्वितीयान्ततया अत्र अस्माभिः अर्थः अवगम्यमानः अस्ति। प्रयोगे तु ब्राह्मणात् छंसि इत्यत्र ब्राह्मणात् इति पञ्चमी श्रूयमाणा वर्तते। कथम् एषा व्यवस्था? कथयति ननु ब्राह्मणानि शंसति इत्यर्थे कथं पञ्चमी? नाम ब्राह्मणानि शंसति इति तत्र शंसनक्रियायाः कर्मरूपाणि भवन्ति ब्राह्मणानि। ब्राह्मणानि नाम एतेन ब्राह्मणभागविशेषः, वेदभागविशेषः अथवा ब्राह्मणग्रन्थविशेषचर्चा अत्र जायमाना वर्तते। अचिरेण अत्र स्पष्टः भविष्यति विषयः। नाम ब्राह्मणानि कानि? अत्र ब्राह्मणशब्देन क्षत्रियादयः ये वर्णाः वर्तन्ते तेन अत्र मन्तव्यः, तेन ग्राह्याः। अस्तु, तर्हि कथयति ब्राह्मणानि शंसति इत्यर्थे कथं पञ्चमी? समीचीनं। तत्र पञ्चम्याः विधानं कुतः? कथयति विधाय वाक्यानि हि कथयति विधायकवाक्यानि हि ब्राह्मणशब्देन उच्यन्ते। यः संशयः आरब्धः अस्ति तं संशयं बुद्धौ स्थापयन्तु। नाम ब्राह्मणानि इति विग्रहे श्रूयते द्वितीया, परन्तु पञ्चमी तत्र पदे श्रूयते, निष्पन्ने पदे श्रूयते ब्राह्मणात् छंसिनः इत्यत्र। तर्हि द्वितीयार्थे पञ्चमी विभक्तिः कुतः आगता? एतां शङ्कां बुद्धौ स्थापयन्तु। अस्याः शङ्कायाः अथवा अस्य विषयस्य समाधानाय तत्र किञ्चित् विवरणम् अपेक्षितं। तद्विवरणम् अस्माकं कृते व्याख्याता बोधयन् अस्ति। अग्रे पश्यन्तु। विधायकवाक्यानि हि ब्राह्मणशब्देन उच्यन्ते। आदौ ब्राह्मणशब्दस्य अर्थं बोधयन् अस्ति। यानि विधायकवाक्यानि वर्तन्ते ब्राह्मणशब्देन उच्यन्ते। तत्र कथयति अग्रे कर्मच्योदना ब्राह्मणानि इति कल्पसूत्रात्। कल्पसूत्रे तथा लक्षणम् उक्तं वर्तते। नाम ब्राह्मणानि कानि? नाम कर्मचोदना या वर्तते, चोदना नाम प्रेरणा। नाम कर्मणः चोदना अथवा कर्मणः चोदनापराणि यानि वाक्यानि वर्तन्ते तानि विधायकवाक्यानि भवन्ति, तानि च ब्राह्मणानि भवन्ति इति कल्पसूत्रे उच्यते। अग्रे शेषे ब्राह्मणशब्दः
इति जैमिनिना महर्षिणा अपि उच्यते। किं तस्य अर्थं कथयति इति मन्त्रभिन्नवेदभागे नाम मन्त्रान् अतिरिच्य यः वेदानाम् अर्थपरः यः भागः वर्तते, वेदानाम् अर्थं स्फोरयति अथवा स्पष्टयति यः भागविशेषः, वाक्यसमुदायविशेषः, तस्मिन् मन्त्रभिन्नभेदभागे ब्राह्मणशब्दस्य जैमिनिना सङ्केतितत्वात् नाम जैमिनिना तत्र ब्राह्मणशब्दः एषः भवति नाम शेषे नाम मन्त्रभिन्नः यः अवशेष्टः भागः वर्तते, येन भागेन अथवा यैः वाक्यैः अथवा यैः तत्र नाम मन्त्रविशेषैः नाम वेदभिन्नैः ब्राह्मणग्रन्थेषु विद्यमानाः सन्ति ये विषयाः, तद्विषयपरकाणि यानि वाक्यानि सन्ति, तैः वाक्यैः तत्र ब्राह्मणशब्दः अथवा ब्राह्मणग्रन्थाः ग्राह्याः इति जैमिनिना अपि शेषे ब्राह्मणशब्दः इति वचनेन सङ्केतः प्रदत्तः वर्तते। समीचीनम्। अग्रे कथयति एतादृशब्राह्मणभागस्य न क्वापि शंसनं विहितं। शंसनं नाम स्तुतिः अथवा कथनविशेषः अथवा वचनविशेषः। शंसनं न क्वापि विहितं। समीचीनम्। ऋचः शंसति निविदः शंसति इति श्रुतिषु इत्यत आह। नाम ऋचः शंसति नाम ऋचः नाम ऋग्वेदमन्त्राः ये वर्तन्ते तेषां ऋग्वेदमन्त्राणां स्तुतिं करोति। अथवा निविदः शंसति, तत्र निविद् भवति मन्त्रपदभेदः, नाम मन्त्रपदानामेव कश्चन भेदविशेषः भवति, निविद् इत्युच्यते। अतः ताः निविदः शंसति। निविद् इत्यत्र द्वितीयाविभक्तेः बहुवचनं वर्तते। ऋचः इत्यत्रापि द्वितीयाविभक्तेः बहुवचनं वर्तते। शब्दद्वयमपि स्त्रीलिङ्गे, ऋच् इत्यपि स्त्रीलिङ्गे भवति, निविद् इत्यपि स्त्रीलिङ्गे एव भवति। अतः ऋचः शंसति निविदः शंसति इति श्रुतिषु, नाम तत्र ऋचामेव शंसनं भवति, निविदामेव शंसनं भवति इति तत्र इति श्रुतिषु नाम इति श्रुतिषु तथा वर्णनं लभ्यते। इत्यतः आह इत्यतः तत्र ब्राह्मणाच्छंसिन इति प्रयोगस्य अर्थस्फोरणं कुर्वन् तत्र कथयति, मूले किं कथयति, ब्राह्मण इति। मूले पश्यन्तु, ब्राह्मणे विहितानि शस्त्राणि, व्याख्याता अग्रे पुनः इङ्गितं करोति शस्त्राणि इति, नाम उपरि गत्वा तद्वाक्यं पठन्तु इत्यर्थः। कथयति ब्राह्मणे विहितानि शस्त्राणि। तत्र आदौ ब्राह्मणे यानि येषां शस्त्राणां व्यवहारः कृतः, तानि शस्त्राणि कानि, तेषां शस्त्राणां विषये आदौ अस्माकं कृते बोधयन्नस्ति व्याख्याता। पश्यन्तु किं कथयति, ऋचां निविदां च सङ्घः शस्त्रम् इति। तत्र ऋग्मन्त्राः ये भवन्ति, ऋग्वेदस्य ये मन्त्राः वर्तन्ते, अपि च निविदः याः वर्तन्ते नाम मन्त्रविशेषाः एव तेऽपि, ताः अपि तेषां सङ्घः नाम समूहः शस्त्रम् इत्युच्यते वेदे। लोके तु शस्त्रं नाम असिः, खड्गः, धनुः इत्यादयः शब्दाः शस्त्रत्वेन व्यवह्रियन्ते। अत्र तु ऋचां निविदां च यः सङ्घः, सः सङ्घः शस्त्र इति शब्देन व्यवह्रियते। समीचीनम्। उपचारात् इति कथयति लक्षणया इत्यर्थः। मूले उक्तं नाम ब्राह्मणे विहितानि शस्त्राणि ब्राह्मणानि भवन्ति इत्यर्थः। कुतः? उपचारात् नाम लक्षणया, लक्षणाम् आश्रित्य। अत्र साक्षात्
अभिधार्थः न स्वीक्रियते। अभिधार्थः यदि स्वीक्रियेत तर्हि तु खड्गादिपरः अर्थः अत्र गृहीतः स्यात्। अतः उपचाराणां लक्षणया अयम् अर्थः गृह्यते इति। अतः ब्राह्मणानि इत्यनेन अस्माभिः किं ज्ञातं, तत्र ब्राह्मणे विहितानि यानि शस्त्राणि नाम तत्र ऋचां निविदां च सङ्घः नाम समूहः, नाम ऋग्वेदमन्त्राणां समूहविशेषः, निविदां समूहविशेषः, सङ्घः तत्र शस्त्रमुच्यते। तानि ब्राह्मणानि, अतः एतादृशः सङ्घः अथवा समूहः ब्राह्मणग्रन्थेषु भवति इति कृत्वा तानि ब्राह्मणानि इत्युच्यन्ते। समीचीनम्। अस्तु, अग्रे तत्र कथयिष्यति। अस्य उदाहरणस्य सिद्धिः अग्रे कर्तव्या वर्तते। तत्र कश्चन समयः अपेक्षितः। अतः वयम् अद्य अस्य वार्तिकस्य किञ्चिदेव आरम्भं कृतवन्तः स्मः। अतः अद्य एतावदेव अस्माकं पाठसमयः समाप्तः इति कृत्वा एतावन्तं विषयं वयं बुद्धौ स्थापयामः। श्वस्तनपाठे अग्रे अस्य स्पष्टता भविष्यति। पूर्णतया वयम् अस्य वार्तिकस्य विशिष्टस्य अस्य उदाहरणस्य स्पष्टतां कुर्मः। मङ्गलं। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।